व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभृत्प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। एतस्मिन् पटले विद्यमानाः अवलोकयन्तः शृण्वन्तः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सर्वे सहृदयाः श्रोतारः एतस्य पटलस्य सञ्चालकः राजकुमारः समेषाम् एतस्मिन् महाभाष्य व्याख्याने स्वागतं वर्तते। ह्यस्तने आनुषांगिक प्रयोजनेषु तावत् यस्तु प्रयुङ्क्ते इत्यस्य व्याख्यानं जातमासीत्। अद्य अविद्वांसः इति प्रयोजन विषये व्याख्यानं भविष्यति। अतीव महत्वपूर्णं व्याख्यानमिदं वर्तते। एतस्य भाष्यकाराः कथयन्ति अविद्वांसः प्रत्यभिवादे नाम्नो येन प्लुतिं विदुः कामं तेषु तुबुप्रोष्य स्त्रीष्वीवायमहं वदेत् स्त्रीवन्मा भूम इत्यध्येयं व्याकरणम्। अस्माकं भारतीय संस्कृतौ एका परंपरा भवति यत्र यदा कश्चन अस्मात् श्रेष्ठः आयाति तं वयं प्रणमामः, अभिवादनं कुर्मः। अभिवादनस्य अनेके तत्र नियमाः सन्ति। कथम अभिवादनं कर्तव्यं, कया रीत्या तत्र अभिवादनं कुर्यात्, गुरोः अभिवादनं कथं करणीयम्, इष्टदेवस्य अभिवादनं कथं करणीयम्, मित्रैः सह अभिवादनं कथं कुर्यात्, एवं सर्वं बहु प्रपञ्चितं वर्तते तत्र स्मृतिग्रन्थेषु। एवं अभिवादनस्य अनन्तरं प्रत्यभिवादः भवति। पूर्वम् अभिवादनम्, अनन्तरं प्रत्यभिवादनम्। प्रत्यभिवादनम् इत्यस्य किं स्वरूपं वर्तते, प्रत्यभिवादनं नाम किम्, अभिवादनं नाम किम् इत्यस्यपि विचारः भवति। तत्र अभिवादनं क्रियते यः अस्मात् श्रेष्ठः वर्तते, प्रायः तं प्रति अभिवादनमेव मुख्यम् अभिवादनं वर्तते। ये अस्माकं गुरवः, पितरः, ज्येष्ठभ्रातरः ये सन्ति, तान् प्रति अभिवादनं भवति। अभिवादनस्य सामान्यरूपेण स्वरूपं वर्तते करशिर संयोगानुकूल व्यापारः। करशिर संयोगानुकूल व्यापारः सामान्य रूपेण अभिवादनं भवति। तत्र कथं करणीयम् इति विषयेपि तत्र विचारः भवति। कीदृशम् अभिवादनं करणीयम्। अभिवादन विषये तत्र तावत् प्रतिपादितमस्ति यत् यथा ते अस्माभिः ज्येष्ठाः सन्ति तान् प्रति तथैव अभिवादनं करणीयम्। अर्थात ये
तत्रापि वर्णप्रकारेणापि अभिवादनस्य विषयः वर्तते। यः तत्र ब्राह्मणः सः तत्र अंजलिं विधाय कर्णपर्यन्तम् अंजलिं करोति अभिवादनाय। यश्च क्षत्रियः सः कंठं यावत् अंजलिं विदधाति। यश्च वैश्यः सः अंजलिं तत्र तावत् वक्षस्थल पर्यन्तं प्रसार्य हस्तौ एवं रूपेण तत्र प्रणामं करोति। अनन्तरं यः शूद्रः सोऽपि तत्र उरास्थलं यावत् अंजलिं विधाय तत्र नम्रीभूय प्रणामं करोति। एवं रूपेण तत्र प्रणामस्य अभिवादनस्य प्रकारः कथितः वर्तते। अपि च स्वकीय नाम उच्चार्य प्रणामं कुर्यात्। अभिवादात् परो विप्रो जायंसम् अभिवादयन् असौ नाम अहमस्मीति स्वं नाम परिकीर्तयेत्। एवं रूपेण तत्र कथितं वर्तते मनुस्मृत्याम् यत् स्वनाम उच्चारण पूर्वकं प्रणामं कुर्यात् यः ज्येष्ठः वरिष्ठः तम् इति नियमः। अपरोपि एकः नियमः वर्तते अस्माकं परम्परायां। गोत्रनाम प्रवरनाम तत्र स्वशाखा वेदनाम पूर्वक पितृनाम पूर्वक स्वनाम उच्चार्य अभिवादनं कुर्यात्। यथा मदीयं नाम वर्तते शुक्लो भगवत्शरणः इति। तेन गर्गगोत्रः शुक्लयजुर्वेदमाध्यन्दनिशाखाध्यायी पंचप्रवरान्वितः स्वर्गीय श्रीरामकृष्णपुत्रः भगवत्शरणः भो गुरो त्वाम् अहम् अभिवादये। एवं रूपेण मम प्रणामः मम गुरोः कृते भवति। तदा गुरुः तत्र भवति आयुष्मान् भव सौम्य भगवत्शरण एवं रूपेण तत्र प्रीतिं विदधाति। एतः अयं नियमः कश्चन वर्तते। तथैव अयं नियमः यः अस्ति तस्य पालनं कः कर्तुं शक्नोति? यः व्याकरणं जानाति स एव अत्र प्लुत विधानं करणीयम्। अत्र प्लुत विधानं न करणीयम्। अत्र प्लुत विधानाय एकं सूत्रं पाणिनेः भवति। प्रत्यभिवादे शूद्रे अशूद्र विषये प्रत्यभिवादे यद वाक्यं तस्य टेः प्लुतः स्यात् सचोदात्तः। अर्थात शूद्र भिन्नं यत् प्रत्यभिवादनम्। शूद्र विषये कथितं वर्तते तत्र प्लुत करणं न विधेयम्। तस्य किं कारणम् इति विषये कदाचित् कस्मिन् दिने व्याख्यानं भविष्यति। यतो हि अस्माकं या परंपरा वर्तते सा पूर्णरूपेण वैज्ञानिकी परंपरा वर्तते। एवं नास्ति एतस्य कृते यः अन्यः नियमः एतस्य कृते यः अन्यः नियमः तत्र कदाचित् द्वेषः वर्तते इति नास्ति। सर्वेऽपि परंपरायां भ्रातृवत् सन्ति। अतएव केवलम् अस्माकं संस्कृतौ एव अयं नियमः वर्तते यत्र भवतु विश्वमेकनीडम् इति अस्माकं वेदस्य उद्घोषः। अस्माकं संस्कृतौ सर्वं विश्वम् एकं नीडं भवति। वसुधैव कुटुम्बकम् इति भावना केवलम् अस्माकम् एव संस्कृतौ वर्तते। पश्यन्तु तावत् ग्रामेषु भवतु कश्चन तद्भिन्न भिन्न जातीयः तर्हि सोऽपि भवतां कश्चन भ्राता भवति, कश्चन पितृव्यः भवति, कश्चन पितामह तुल्यः भवति। तादृशः एव संबोधन विशेषोऽपि अस्माभिः सर्वैः क्रियते। एषा परंपरा अन्यत्र कुत्रापि नास्ति। अतः द्वेषस्य तु संभावनैव नास्ति। केवलं तत्र शास्त्रीयः यः निर्देशः वर्तते तत्रापि कश्चन वैज्ञानिक तत्र स्वरूप विशेषः वर्तते।
तमेव स्वरूप विशेषमादाय एते नियमाः शास्त्रैः प्रतिपादिताः यत् प्रत्यभिवादन विषयेऽपि कुत्र प्लुतकरणं भवति कुत्र न भवति इति। तत्र यदा कश्चन ब्राह्मणः अभिवदति, क्षत्रियः अभिवदति, वैश्यः वदति, तस्य अभिवादनानन्तरं तस्य नाम्नः प्लुतिः विधेयः। यथा आयुष्मान् भव देव दत्त एवं रूपेण। तत्र एतत् प्लुत विधानं प्रत्यभिवादे शूद्रे इति सूत्रेण भवति। तस्य वाक्यस्य यः टी भवति तस्य टेः प्लुतकरणं विधीयते, स च तत्र उदात्तः भवति। तत्र एतस्मिन् सूत्रे प्रयोगोऽपि दत्तः वर्तते। अभिवादय देव दत्तोऽहम् आयुष्मान् भवदेव दत्त इति। अत्रापि तथैव प्रतिपादितं वर्तते। स्त्रियां न, अर्थात काचन स्त्री प्रणमति यत अभिवादये गार्गी अहम, मालती अहम, अंजलि अहम एवं रूपेण, तदा आयुष्मती भव गार्गी एवं रूपेण अत्रापि प्लुत विधानं न भवति। अनेन तात्पर्यम् आगच्छति परम्परायां यस्य वेदे अधिकारः तस्यैव प्रत्यभिवादनानन्तरं तस्य नाम्नः यः टिः तत्र प्लुत विधानं भवति। अतएव ये ब्राह्मणाः, क्षत्रियाः, वैश्याः सन्ति, किन्तु ये भ्रात्याः सञ्जाताः, तेषां नाम्नः अपि प्लुतकरणं न भवति। तद्वत्वात् भ्रात्यानामपि शूद्रवत्वं वर्तते। केवलं जात्या एव यः वर्तते, कर्मणा यस्य ब्राह्मणत्वं, क्षत्रियत्वं, वैश्यत्वं नास्ति, अथ च समयेन संस्कारः यस्य नैव जातः, यस्य दुराचारे रतः वर्तते, एवं भूतः यः कश्चन वर्तते ब्राह्मणः, क्षत्रियः, वैश्यो वा, तत्रापि शूद्रवद् व्यवहारः भवति इति कृत्वा तस्यापि तस्य नाम्नः अपि प्लुत विधानं न भवति इति शास्त्राज्ञा वर्तते। एवं रूपेण प्लुत विधानं कुत्र भवति कुत्र न वा भवति इति विषये विचारः वर्तते। तत्र प्लुत विधानं कुत्र स्यात्? यदा कदाचित् तत्र गोत्रस्य नाम भवति, यथा गार्ग्यः, यथा कश्चन कथयति अभिवादये देवदत्तः गार्ग्यः अहम् एवं रूपेण, तदा गार्ग्य इत्यत्रापि प्लुतकरणं भवति न वा भवति इत्यपि काचन आशंका जायते। तत्रापि कथयन्ति आचार्याः, नाम गोत्रं वा यत्र प्रतिवादवाक्यान्ते प्रयुज्यते तत्रैव प्लुत इष्यते। अर्थात यद् वाक्यम् अभिवादनस्य वर्तते तत्र नाम वा अन्ते भवतु, गोत्रं वा अन्ते भवतु, तत्र प्रत्यभिवादवाक्यान्ते अपि यस्य शब्दस्य अन्ते प्रयोगः स च शब्दः नामवाची स्यात्, गोत्रवाची वा स्यात्, तत्रैव प्लुतः भवति। अतएव यत्र तादृशं तत्र शब्दस्वरूपं नैव प्रयुक्तं वर्तते तत्र प्लुत विधानो न भवति। यथा आयुष्मान एथि, एथि शब्दः न तु तत्र गोत्रवाची वर्तते न च तत्र नामवाची भवति इति कृत्वा तत्र प्लुत विधानं नैव जायते। एवं कश्चन नियमः शास्त्रकारैः उपादितः। अपि च एकं वार्तिकमपि तत्रैव उल्लिखितं वर्तते, भोराजन्य विषां वेति, अर्थात भो शब्दस्य यत्र अन्ते प्रयोगः, राजन्य अर्थात तत्र क्षत्रियवाचिनः शब्दस्य यत्र प्रयोगः, वैश्यवाचिनः शब्दस्य यत्र प्रयोगः, तत्रापि टेः प्लुतं तु भवति किन्तु विकल्पेन भवति। यथा आयुष्मान एधि भोः, अत्र भो इत्यत्र प्लुतिकरणं भवति। आयुष्मान एधि इन्द्रवर्मन्, वर्मान्तं क्षत्रियस्य नाम कुर्यात् इत्यपि कश्चन नियमः वर्तते। अतः यत्र राजन्यवाची शब्दः वर्तते इन्द्रवर्मन् इति, वर्मन् इति शब्दः, तत्रापि प्लुत विधानं विकल्पेन भवति। एवं आयुष्मानेदि इन्द्रपालित, तो पालित इति नाम भवति, इन्द्रपालित इति वैश्यस्य नाम।
अत्रापि प्लुतकरणं भवति किन्तु विकल्पेन भवति इति प्रत्यभिवादवाक्यस्य स्वरूपं वर्तते। इत्थं प्लुतविधानं यत् वर्तते तत्र प्लुतविधानो कश्चन यः वैयाकरणः स एव कर्तुं शक्नोति। अत्र प्रश्नः उदेति प्रत्यभिवादनं नाम किम्? अत्र एतस्य प्रत्यभिवादनस्य लक्षणं भवति विधिवद अभिवन्यमानं प्रति विधिवद आशीर्वचनं प्रत्यभिवादः। अर्थात यह शास्त्रपूर्वकम् अभिवादनं विदधाति तम प्रति शास्त्रपूर्वकं यत् आशीर्वचन कथनं वर्तते तत् प्रत्यभिवादनं कथ्यते। तत्र प्रत्यभिवादन विषये नाम उच्चारणं करणीयम्। अभिवादन विषये पूर्व नामोच्चारणम् अनन्तरं प्रत्यभिवादन विषये अपि नामोच्चारणम्। तत्र सर्वत्र अयं नियमः वर्तते यत् स्वनाम पूर्वक स्वपितृनाम स्वनाम पूर्वक गोत्रनाम पूर्वकमेव तत्र अभिवादनं कुर्यात् इति शास्त्रीयम् अभिवादनं। तत्र प्रश्नः उदेति यत् आत्मनाम गुरोर्नाम नामातिकृपणस्य च श्रेयस्कामो न गृह्णीयात् ज्येष्ठापत्यकलत्रयोः इति कश्चन नियमः वर्तते। यः स्वकीयं श्रेयस्कामः वर्तते सः स्वकीयं नाम गुरोः नाम अतिकृपणस्य नाम ज्येष्ठपुत्रस्य नाम स्वकीय धर्मपत्न्याः नाम नोच्चारयेत्। अधुना तु प्रायः पत्न्याः नाम पत्युः नाम सर्वेपि उच्चारयन्ति। तत् शास्त्रविरुद्धं वर्तते। शास्त्रे तावत् पत्युः नाम पत्न्या धर्मपत्न्याः नाम तत्र नोच्चारणीयम्। कश्चन अन्यः शब्दः तस्य कृते भवेत् येन तत्र तादृशः व्यवहारः स्यात्। तत्र पूर्वकाले प्रायः नाटकेषु तादृशः प्रयोगः दृश्यते। पत्नी स्वपत्युः नाम विषये आर्यपुत्र इति कथितवती आसीत्। पतिश्च तत्र पत्न्याः नाम विषये केवलं तत्र देवी इति सुन्दरी इति एवं रूपेण तादृशं सम्बोधनं पूर्वम् आसीत्। अधुना तु कश्चन तत्र पाश्चात्यः नियमः अस्माकं भारतीयैः अपि आश्रितः। सः नियमः शोभनः नास्ति। स्वकीये तत्र स्वकीयायां संस्कृतौ एव ये नियमाः सन्ति ते नियमाः अस्माभिः पालनीयाः रक्षणीयाः। ते वैज्ञानिकाः शुद्धाः अस्माकं कृते उपयोगिनः सन्ति। अस्तु तर्हि अयं यः नियमः वर्तते आत्मनाम गुरोर्नाम नामातिकृपणस्य च श्रेयस्कामो न गृह्णीयात् ज्येष्ठापत्यकलत्रयोः इति नियमस्य सत्त्वात् पुनः आत्मनाम उच्चारणपूर्वकम् अभिवादनं कथं करणीयं भवेत् इति कश्चन तत्र जिज्ञासा विशेषः भवति। तत्र उच्यते वेदांग ज्योतिषे तत्र कथितं वर्तते नक्षत्रदेवता एताभिर्यज्ञकर्मणि यजमानस्य शास्त्रज्ञ नाम नाक्षत्रजं स्मृतम्। अर्थात ये नक्षत्र देवता सन्ति तो तैः देवताभिः यज्ञकर्मणि यजमानस्य नाक्षत्रजं नाम शास्त्रज्ञैः करणीयम्। तो नाक्षत्रजं नाम तत्र गृह्णीयात् तदेव रूपेण बौधायन तत्र गृह्यसूत्रेऽपि कथितं वर्तते पुत्रस्य नाम गृह्णाति रौहिणाय तिष्याय इति। अर्थात नाक्षत्रजं नाम गृह्णीयात्। तत्रैव अग्रे तत्र आपस्तम्भ गृह्यसूत्रे लिखितं वर्तते नाक्षत्रजं नाम च निर्दिशति। नाक्षत्रजं नाम तत्र निर्दिशेत्। किंतु आश्वलायन श्रौतकारिकायां तत्र लिखितमस्ति निर्दिशेत् यजमानः स्वं नाम व्यावहारिकं नाक्षत्रं च यथा कृष्ण शर्मा रौहिण इत्यपि। तत्र आश्वलायन तत्र श्रौतसूत्रानुसारेण यत् साम्व्यवहारिकं नाम अर्थात अस्माकं व्यवहारे यन्नाम वर्तते तस्यापि ग्रहणं कर्तुं शक्यते। किन्तु तत्र नाक्षत्रं नामपि योजनीयं भवेत्। यथा कृष्ण शर्मा रोहिणः भो गुरो त्वाम् अभिवादये
अथ च प्रत्यभिवादम् तत्र वाक्ये आयुष्मान भव कृष्ण शर्मन् रौहिणेय। तो अत्र रौहिणेय अत्र रोहिण शब्दः वर्तते या रोहिण इति शब्दः वर्तते तस्य टी यः भवति णकार घटकः अकारः तस्य प्लुत विधानं करणीयम् इति कश्चन नियमः अत्र भवति। एवं रूपेण तत्र गोभिलगृह्य सूत्रेऽपि प्रतिपादितम् अविवादनीयं नामधेयं कल्पयित्वा देवताश्रयं वा नक्षत्राश्रयं वा गोत्राश्रयमप्येके यथा अस्माभिः पूर्वं कथितं यत्र अस्माकं यन्नाम वर्तते तद् नक्षत्रमपि नाम भवति, देवताश्रयकमपि नाम भवति, गोत्राश्रयकमपि नाम भवति। तो तस्मिन् विषये तत्र तादृशं नामधेयम् उच्चारणीयम्। नामकरणं कथं भवति, नामकरणस्य किं स्वरूपं वर्तते इति विषये दशम्यां पुत्रस्य इति विषये अहं सम्यक्तया एतस्य व्याख्यानं शास्त्ररीत्या करिष्यामि। अधुना तावत् तत्र अभिवादनवाक्यविषये केन रूपेण तत्र नाम उच्चारणीयं भवति, कथं तस्य कृते व्याकरणस्य आवश्यकता भवति इति विषये अहं विचारयामि। तो अभिवादनीयं च समीक्षेत तन्माता पितरावेव विद्यातामोपनयनात् इति तत्र गोभिल तत्र आश्वलायन गृह्य सूत्रे कथितं वर्तते यत् माता पितरौ एव विद्याताम् उपनयनात् तत्र अभिवादनम् अर्थात् उपनयनानन्तरं यत् तत्र ये अस्माकं माता पितरौ भवतः अथ च अस्माकं ते गुरवः भवन्ति तान् प्रति तत्र अभिवादनं भवति। एवमेव तत्र कथितं वर्तते असौ नामेति नामधेयं गृह्णाति। तत्र अर्थात् स्वकीयं यत् सां व्यावहारिकं नाम तन्नाम पूर्वकमपि अभिवादनं भवति। तत्र श्रुतौ अपि तादृशः वर्तते छान्दोग्योपनिषदि जावाला तु नामाहमस्मि सत्यकामो नाम त्वमस्मि ससत्यकाम एव जावालः ब्रुवीथः। अर्थात् यदा तत्र सत्यकामः स्वगुरून् प्रति प्रणामं विदधाति तदा तत्र भो गुरो सत्यकाम जावालः अहं भवन्तम् अभिवादये एवं रूपेण तत्र अभिवादनं करिष्यति। तस्य गुरुः तत्र प्रत्यभिवादनं यद् वाक्यं वदिष्यति तत्स्वरूपं भविष्यति आयुष्मान् भव सत्यकाम जावाल एवं रूपेण। तत्र जावाल घटकः लकार घटकः अकारः सः तत्र प्लुतः भविष्यति प्रत्यभिवादे शूद्र इति सूत्रेण। एवं रूपेण तत्र विचारः कृतः वर्तते। तर्हि एतस्य प्रश्नस्य समाधानं कथं जातं यत् आत्मनाम गुरोर्नाम नामातिक्रमणस्य इत्यस्य एतस्मिन् विषये तत्र आचार्यैः प्रतिपादितं यत् यत्र विधिः तादृशः भवति यत् एवं भूतम् आचरणम् आचरणीयमेव रूपेण। तो शास्त्र द्वारा बोधितः यह विधिः यत्र नामोच्चारणं करणीयं तत्र नामोच्चारणं कुर्यात्। सामान्य रूपेण यत्र कथनं वर्तते तत्र सर्वत्र स्वनाम स्वमुखेन न उच्चारयेत्। स्वपत्युः नाम, स्वपत्न्याः नाम, ज्येष्ठपुत्रस्य नाम अथ च ये अस्माकं वरिष्ठाः ज्येष्ठाः गुरवः मातरः पितरः सन्ति तेषां च नाम सामान्य रूपेण तत्र व्यवहारे न कुर्यात्। किन्तु यत्र शास्त्रस्य कथनं वर्तते शास्त्ररीत्या तेषां नामोच्चारणमपि विधिसम्मतं वर्तते। यत्र कुत्रापि तथा उच्चारणं भवति अथवा यः कश्चन पृच्छति यत्र अस्माकं परिचयः तत्र दीयते तस्मिन् समये तु तत्र नामोच्चारणं भवति। किन्तु सामान्येन व्यवहारविषये यथा स्वयं स्वमित्रस्य नाम तत्र उच्चार्य व्यवहारं कुर्मः तादृशः व्यवहारः पितरं प्रति मातरं प्रति गुरुं प्रति ये अस्माकं ये ज्येष्ठाः वरिष्ठाः पितृव्यादयः मातुलादयः सन्ति तान् प्रति तथा व्यवहारः न कुर्यात् इति कश्चन नियमः। एवमेव नियमः सर्वत्र पालनीयः भवति। अतएव भाष्यकारः कथयति प्रत्यभिवादवाक्ये तत्र प्लुतविधानं करणीयम् इति। तत्र एतत् कथनं महाभाष्यकारस्यैव नास्ति,
एषः विधिः तत्र शास्त्रीयः विधिः वर्तते यस्य विधानम् अत्र बोधनं स्मारणम् अत्र आचार्यैः विहितं तत्र प्लुत विधानं करणीयम् अर्थात यः कश्चन विद्वान् जनो वा प्रत्यविवाद वाक्यान्ते प्लुत विधानं कर्तुं शक्नोति तम प्रत्येव शास्त्रीयम् अभिवादनं करणीयम्। तर्हि शास्त्रीयवादिनां नाम किम्? स्वनाम पूर्वक स्वगोत्र पूर्वक स्वपितृनाम पूर्वक स्वनामोच्चारण पूर्वकम् अभिवादनं यथा अस्माभिः पूर्वमुक्तं तत्र शुक्ल यजुर्वेद माध्यान्धनिशाखाध्यायी पंचप्रवरान्वितः गर्गगोत्रः श्रीरामकृष्णपुत्रः भगवत्सरणः अहं भो गुरु त्वाम् अभिवादये इति मदीयः प्रणामः अभिवादनं वा भवति। तदनन्तरं मम गुरुः कथयिष्यति भो गर्गगोत्र भगवत्सरण श्रीरामकृष्णपुत्र भगवत् तत्र नाम पश्चात् भविष्यति श्रीरामकृष्णपुत्र भगवत्सरण आयुष्मान भव इति पूर्वमागमिष्यति आयुष्मान भव भगवत्सरण इति रूपेण तत्र नकार घटकः आकारः मम नामनि तत्र प्लुतः भविष्यति। एवं यः प्लुत करणे समर्थः तान् प्रति एवं भूतम् अभिवादनं करणीयम्। यश्च प्लुत विधानं नैव जानाति किन्तु अस्मात् वरिष्ठः वर्तते श्रेष्ठः वर्तते तं प्रति अभिवादनं कथं कुर्यात्? तो अभिवादे अहम भोः इति अभिवादे अहम तत्र नाम ग्रहण पूर्वकं प्रणामं न कुर्यात् अभिवादनं न कुर्यात्। को कामं तेषु विप्रोष स्त्रीषु इव अयम् अहं वदेत् अयम् अहं वदामि अयम् अहम् अभिवादये एवं रूपेण वदेत्। अपि च एवं भूतम् अभिवादनं केवलं ये पुरुषाः सन्ति तान् प्रत्येव कुर्यात्। या काचन स्त्री भवति अस्माकं पूज्या माता भवतु गुरुपत्नी वा भवतु अस्माकं भ्रातृजाया वा भवतु पितृव्यानी वा भवतु मातुलानी वा भवतु एताः सर्वाः प्रति तत्र अयमहं भवतीम् अभिवादये एवं रूपेण सापि आयुष्मान भव एवं कथयिष्यति सा च प्लुत विधानं न करिष्यति एवं रूपेण तत्र भवति। अर्थात ये प्रत्यविवाद वाक्यान्ते प्लुत विधानं कर्तुं समर्थाः सन्ति तान् प्रति एव शास्त्रीयं प्रणामं तत्र गोत्र वेदादि नाम पितृनाम पूर्वकं प्रणामं कुर्यात्। ये च तथा कर्तुं समर्थाः न सन्ति तान् प्रति अयम् अहं भोः प्रणमामि एवं रूपेण तेव तत्र अभिवादनं प्रणामं वा कुर्यात् इति कश्चन नियमः शास्त्रीयः तत्र स्मृतिग्रन्थेषु गृह्यसूत्रादिग्रन्थेषु तत्र प्रतिपादितं वर्तते। अत्र भाष्यकारः कथयति चेत् भवन्तः तादृशं प्रणामं कर्तुं प्रणामस्य प्रत्यभिवादन यद्वाक्यं वर्तते तत्र प्लुत विधानं कर्तुं भवन्तः समर्थाः न सन्ति तर्हि भवन्तं प्रत्यपि अयम् अहं भोः अभिवादे इत्येव प्रणामस्य स्थितिः स्यात्। अर्थात् स्त्रीवत् प्रणामस्य स्थितिः स्यात्। स्त्रीवत् प्रणामस्य स्थितिः भवतः विषये न भवेत् इति कृत्वा प्रत्यभिवाद वाक्यांते प्लुत विधान सामर्थ्यं भवत्सु स्यात् भवत्सु स्यात् एतदर्थं तत्र व्याकरणस्य अध्ययनं करणीयम्। अन्यथा व्यवहारे भवतः तत्र उपहास्यता स्यात् समाद्भेतोः तत्र तादृशः व्यवहारः न भवेत् इति अध्येयं व्याकरणम्। अतएव भगवान् भाष्यकारः कथयति स्त्रीवन् मा भूमो इत्यध्येयं व्याकरणम्। एवं रूपेण तत्र समाधानं आचार्याः भाष्यकाराः कृतवन्तः सन्ति। अन्यत् प्रयोजनं वर्तते विभक्तिं कुर्वन्ति इति। विभक्तिं कुर्वन्ति इति एकः
यद्यपि प्रयोजन विशेषः पूर्वमपि आगतः वर्तते, यत्र कथितमस्ति पूर्वमपि तत्र रक्षोः गमलगो सन्देहः प्रयोजनम् इति विषयेपि तत्र ऊहः विषये न सर्वैर्लिङ्गैः सर्वाभिर्विभक्तिः वेदे मन्त्राः निगदिता चेत् ते च अवश्यं यज्ञगतेन यथार्थं विपरिणमयितव्याः। तो विपरिणमनं यद् भवति तद् विभक्तिकरणम् अत्र भवति। तदर्थं वेदस्य अध्ययनं तत्र प्रतिपादितम् ऊह विषये। अत्र विभक्तिं कुर्वन्ति इत्यनेन किम् अधिकं प्रतिपादयन्ति इति तावत् विलोकनीयं वर्तते। भवन्तः जानन्ति, वस्तुतः अस्माकं यद् अध्ययनं वर्तते तस्य स्वरूपं यथा वयं तस्य प्रयोगं कुर्मः केवलं व्यवहाराय अथवा केवलं तत्र वृत्तिविषये एव तन्नास्ति। वस्तुतः अस्माकं प्रयोजनं वर्तते, तत्र विशिष्टं प्रयोजनं वर्तते। तद्वर्तते केवलं तत्र यज्ञविषये। कथं यज्ञविषये प्रयोजनं वर्तते? यतोहि यज्ञं वै श्रेष्ठतमं कर्म। यज्ञं श्रेष्ठतमं कर्म कथ्यते। कथं श्रेष्ठतमं कर्म? यतोहि यज्ञेनैव सर्वं कार्यं सिद्ध्यति अस्माकं। यज्ञविषये किमपि अधिकं न प्रतिपादनीयम्, अन्यथा एकं व्याख्यानमेव तादृशं स्यात्। सामान्यरूपेण इत्थमेव बोद्धव्यं यत् एतद् स्वरूपं तत्र सामान्यरूपेण तत्र गीतायां प्रतिपादितं स यज्ञः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः एवं रूपेण तत्र पठितव्यम्। यज्ञम् अस्माकं कृते आवश्यकं भवति, यतोहि अस्माकं कृते यत् तत्र या सामग्री आवश्यकी भवति तत्सर्वं यज्ञेनैव लभ्यते। यज्ञेन देवताः प्रसन्नाः भवन्ति, देवताः च प्रसन्नाः सन्तः अस्मान् तत्र बह्व्यः सामग्र्यः विभिन्नरूपेण तत्र प्रयच्छन्ति। वयमपि यागकर्मण देवान् तत्र तेषां स्वागतं कुर्मः, देवान् प्रीणामः एवं रूपेण तत्र तेषामपि प्रीतिर्भवति अस्माकं यज्ञद्वारा। ते च तत्र यज्ञजनं यत् पूर्वं यत् पुण्यं तेन पुण्येन ते प्रसन्नाः सन्तः अस्मान् ते विभिन्नान् पदार्थान् प्रयच्छन्ति इति एव रूपेण तत्र विचारितं वर्तते। तत्र भाष्यकारः तस्मिन्नेव विषये विभक्तिकरणं भवति कुत्र भवति वा एतस्मिन् विषये सम्यक् प्रतिपादयन्ति। तत्र विभक्तिं कुर्वन्ति। याज्ञिकाः पठन्ति प्रयाजाः सविभक्तिकाः कार्याः न चान्तरेण व्याकरणं प्रयाजाः सविभक्तिकाः शक्याः कर्तुम् इति विभक्तिं कुर्वन्ति। एतस्य मुख्यं तात्पर्यं किं वर्तते? प्रयाजाः तत्र मन्त्राः सन्ति प्रयाज विषयकाः। तत्र 8 प्रयाजाः 10 अनुयाजाः एव रूपेण तत्र प्रतिपादितं श्रौतग्रन्थेषु अथ च मीमांसायाम्। 8 प्रयाजाः 10 अनुयाजाः एवं रूपेण तत्र प्रतिपादितम्। यद्यपि एतस्य प्रयाज विषये अथ च बहुव्याख्यानं तत्र कृतं वर्तते अन्यत्र, तर्हि तेषां मन्त्राणां कुत्र भवति सविभक्तिकत्वम् इति विषये बहु प्रतिपादितम्। यद्यपि प्रयाजमन्त्राः सविभक्तिकाः एव तत्र पठिताः सन्ति, तर्हि विभक्ति प्रयाजः सविभक्तिकाः कार्याः इति कथनं कथं तत्र उचितं वर्तते इत्यपि कश्चन तत्र जिज्ञासा विशेषः भवति, प्रश्नो वा भवति। तत्र कथितं वर्तते यत् ऊह्यमानाः या अग्निशब्दप्रकृतिकाः विभक्तिः तद्युक्ताः इत्यर्थः इति प्रतिपादयति
तत्र ऊहिताः मन्त्राः भवन्ति तत्र विभक्तिकरणं वर्तते। यद्यपि सर्वत्र विभक्तिकरणं तादृशं नास्ति, किन्तु केवलम् अग्निशब्दे एव तादृशं स्वरूपम् आगच्छति। अतएव अत्र प्रदीपकारः प्रति प्रयाजमन्त्राः ऊह्यमानाग्निशब्दप्रकृतिकविभक्तियुक्ताः करणीयाः। केन रूपेण करणीयाः इति विषये सर्वत्र नैव प्रतिपादितम्। कुत्र प्रतिपादितं? तो प्रतिपादन तत्र श्रौतग्रन्थेषु सम्यक्तया प्रतिपादितं वर्तते। अतएव अत्र लिखितं वर्तते तत्र प्रयाजानाम् आग्नेयत्वात् सम्पादन सर्वविभक्त्याः ततः प्राप्ता। तो तत्र याग विषये प्रयाजानां प्रयाजमन्त्रः तत्र आग्नेयः। तो आग्नेयत्व सम्पादनाय सर्वविभक्त्याः तत्र प्राप्ता भवन्ति। प्रथमातः सप्तमी पर्यन्तं तत्र यतोहि अग्निः एकः एव भवति इति कृत्वा तत्र अग्निदेवता एकत्वात् तत्र द्विवचनस्य बहुवचनस्य सम्भवत्वं नास्ति। फलतः सर्वत्र एकवचनानि एव प्राप्तानि भवन्ति। तथा तत्र पंचमे प्रयाजे आदौ मध्ये चान्ते च सर्वत्र प्राप्तिर्भवति। अत्र प्रयाजेषु ए विभक्तिः करणीया भवति, किन्तु प्रयाजेषु अनुयाजेषु अग्निविषया विभक्तिकार्याः भवन्ति। तत्र अनुयाज विभक्ति स्वरूपं तत्र आश्वलायन श्रौतसूत्रे कथितम्। देवं वाङ्घ्र्यग्ने वसुमने वसुधेयस्य वेतु देवो नरा संसाग्नौ वसुमने वसुधेयस्य वा इत्येव रूपेण तत्र कथितम्। अर्थात अग्नि विषये वसुमने वसुधेयस्य एवं रूपेण तत्र कश्चन स्वरूप विशेषः तत्र वर्तते। तो केन रूपेण तत्र विभक्ति विधानं या विभक्ति परिकल्पनं कथं कुर्यात् एतस्मिन् विषये तत्र कथितमस्ति। अग्ने अग्ने अग्ना वग्ने अग्निना अग्ने अग्निम अग्ने इति चतुर्षु प्रयाजेषु चतस्रो विभक्तिर्ददाति नोत्तमे इति रूपेण तत्र प्रतिपादितम्। तेन केवलम् अग्नौ अग्नि इत्यस्य सर्वत्र योगः भवति। यतोहि अत्र सम्बुद्धिः सप्तमी विभक्तिः तृतीया विभक्तिः द्वितीया विभक्तिः एतस्मिन् विषये मतभेदः वर्तते। कथं मतभेदः इति अग्रे कथयामि। अथ च तत्रापि तत्र चतुरक्षरं भूयात् इत्यपि लिखितं वर्तते। द्व्यक्षराः सन्तो द्वित्वेनावृत्त्या चतुरक्षराः भवन्ति इति तत्र वचनं वर्तते। तेन अत्र यद्यपि अग्ने इति द्विवचनं, किन्तु यदा अग्ने इत्यस्य अनन्तरं पुनः संबोधनम् अग्ने इति युज्यते अग्ने अग्ने इति चतुरक्षरं भवति, किन्तु यदा तत्र पूर्वरूपं भवति तदनन्तरम् अग्ने अग्ने इति रूपेण सत्त्वात् तत्र त्र्यक्षरं जायते, तथापि तत् सोढ्ढं भवति। एवं रूपेण अग्ने अग्ने इति संबोधने अग्ना वग्ने अत्र चतुरक्षरत्वम् आगच्छत्येव। एवं अग्निना अग्ने तत्रापि चतुरक्षरत्वम् आगच्छति, अग्निमग्ने इत्यत्रापि चतुरक्षरम् आगच्छति। तो अग्ने अग्ने इति संबोधन विभक्ति, अग्नावग्ने इति सप्तमी विभक्ति, अग्नाग्ने इत्यत्र तृतीया विभक्ति, अग्निम अग्ने इत्यत्र चतुर्थी तत्र द्वितीया विभक्ति। एवं रूपेण एताः चतस्रः विभक्तयः अत्र कथिताः सन्ति। किन्तु एतेषां प्रयोगः कथं भवति एतस्मिन् विषये तत्र यथा पूर्वम् अस्माभिः उक्तं यत् चतस्रः विभक्तयः सम्बुद्धि सप्तमी एकवचन, तृतीया एकवचन, द्वितीया एकवचन एवं रूपेण तत्र अग्निशब्दप्रतीकाः विशिष्टाः एते कथ्यन्ते। तेषां मन्त्रस्वरूपम् आगच्छति। ये यजामहे भूर्भुवः सुवः संविद्धौ समिधो गणे गणे आज्यस्य वेतु बहुषट्
इति सम्बुद्धेः उदाहरणम्। अनन्तरं ये यजामहे भूर्भुवः सुवः तनूनपादवग्नावग्न आज्यस्य वेतु बहुषट इति सप्तमी विभक्तेः प्रयोगः। ये यजामहे भूर्भुवः सुवरिडो अग्निना अग्ने आज्यस्य वेतु बहुषट इति तत्र तृतीया विभक्तेः प्रयोगः। ये यजामहे भूर्भुवः सुवर्वर्हिरग्निमग्ने आज्यस्य वेतु बहुषट एव रूपेण तत्र द्वितीया विभक्तेः प्रयोगः। अत्र क्वचित् तत्र भिन्नाः विभक्तयः अपि प्रयुज्यन्ते। तत्र क्वचित् तत्र विपरीत रूपेण, यथा अयम् अत्र नियमः प्रदर्शयति छान्दोग्ये ब्राह्मणे तत्र विभक्तयः तादृशाः प्रतिपादिताः सन्ति। ये यजामहे समिधः समिधो अग्ने अग्ने आज्यस्य वेतु बहुषट, अत्र तु संबोधन विभक्ति वर्तते। अनन्तरं ये यजामहे नराशंसो अग्निमग्ने आज्यस्य वेतु बहुषट, पूर्वं तत्र द्वितीयस्थले सप्तमी विभक्ति प्रतिपादिता आसीत्, अत्र द्वितीया विभक्ति कथिता वर्तते। एवं ये यजामहे इडोग्निना गने आज्यस्य वेतु षौठ तृतीया विभक्ति। ये यजामहे बर्हिरग्नि रग्न आज्यस्य वेतु बहुषट, अत्र प्रथमा विभक्ति कथिता वर्तते। अत्र सप्तमी विभक्ता त्यक्ता वर्तते। एवं रूपेण तत्र तादृशं प्रतिपादनं वर्तते। एवमेव भूयान् विचारः वर्तते सर्वत्र तत्र, यतो हि याग विषयकोऽपि विचारः यः वर्तते सा श्रौतसूत्रानुसारेण भवति। कुत्र विभक्ति केन रूपेण तत्र परिणयितव्या एव अत्रापि तत्र श्रौतग्रन्थाः प्रमाणत्वेन स्वीक्रियन्ते। एवं रूपेण तत्र विभक्ति विषये परिकल्पना वर्तते। पश्यन्तु तावत् यः व्याकरणं नैव जानाति अत्र विभक्ति परिवर्तनं कथं कर्तुं शक्नुयात्। अतएव षडङ्गो वेदो ध्येयो ज्ञेयश्चेत् इति कथितं वर्तते। याजकः अपि स एव भवितुमर्हति यः सम्यक्तया व्याकरणशास्त्रं जानाति, अथ च यः यजमानोऽपि स एव भवितुमर्हति यः सम्यक्तया व्याकरणं जानाति। अन्यथा सः तत्र तादृशाः ये नियमाः वैदिकाः कथिताः सन्ति, यत्र कुत्र विभक्ति विधेया भवति, वचनं परिवर्तनं वा भवति, तस्य सर्वं विधानं कश्चन अवैयाकरणः न कथमपि कर्तुं शक्नोति इति कृत्वा एतादृशः विचारः आचार्यैः प्रदत्तः वर्तते। अतएव एकः अपरोऽपि प्रयोजनविशेषः अत्र प्रतिपादितः आचार्यैः। कीदृशः स? यो वा इमाम् एवं रूपेण, यो वा इमां पदशः स्वरशः अक्षरशः वाचं विदधाति स आर्तुजीनः भवति। आर्तुजीनः स्याम् इत्यध्येयं व्याकरणम्। यो वा इमाम् इति प्रयोजनस्य स्वरूपं किमस्ति? यथा अस्माभिः पूर्वम् उक्तमासीत्, यद् वैयाकरणः यजमानो वैयाकरणः भवेत्, याजकः ऋत्विक् अपि वैयाकरणः स्यात्, स एव आर्तुजीनः भवति। आर्तुजीनः इत्यस्य किं तात्पर्यम्? तो ऋत्विक् इति शब्दादेव आर्तुजीनः शब्दः द्विविधः। एकः यजमानवाचकः, अपरश्च याजकवाचकः अर्थात् ऋत्विक्वाचकः। तो यः यजमानवाचकः शब्दः वर्तते सः ऋत्विजम् अर्हतीति आर्तुजीनः। एकं सूत्रं वर्तते यज्ञर्तिभ्यां घखयौ। यज्ञर्तिभ्यां घखयौ इत्यत्र यज्ञ शब्दात् ऋत्विक् शब्दात् क्रमशः घ प्रत्ययः ख प्रत्ययः क्रियते। यतो हि अत्र ऋत्विक् शब्दः वर्तते, तो ऋत्विजम् अर्हति इति विग्रहे ऋत्विज शब्दात् अत्र ख प्रत्यये तस्य ख इत्यस्य इन आदेशे आदिवृद्धौ सत्याम् आर्तुजीन इति शब्दः निष्पद्यते। स यजमानस्य वाचकः, अर्थात् यज्ञ कर्म यः तत्र यागं यः करोति स एव तो यजमानः यजते इति यजमानः भवति। अत्र एवमेव ऋत्विजः यत् कर्म तत् ऋत्विक् कर्म। तो ऋत्विक् अर्थात् ऋत्विक् कर्म अर्हतीति आर्तुजीनः। एकं वार्तिकं वर्तते अत्र
यज्ञर्तिभ्याम तत्कर्मार्हति इति चोपसंख्यानम्। अर्थात यज्ञ शब्दादेव ऋत्विक शब्दादेव तत्कर्म अर्हति, अर्थात ऋत्विक कर्म अर्हति, यज्ञ कर्म अर्हति, ऋत्विक कर्म अर्हति इति विग्रहेपि यज्ञ शब्दात् ऋत्विक शब्दात् क्रमशः घ प्रत्ययः ख प्रत्ययः भवति। तत्रापि ऋत्विक कर्म अर्हति इति विग्रहे ऋत्विक शब्दात् यदा ख प्रत्ययः भवति तदा आर्तुजीनः शब्दः भवति। स च आर्तुजीन शब्दः तत्र याजकस्य वाचकः ऋत्विजः वाचकः भवति। यतो हि अस्माकं यथा पूर्वमस्माभिः उक्तं तत्र ये साम्प्रतं तु स्थितिः भिन्ना वर्तते। साम्प्रतिं का स्थितिः तामपि वदिष्यामि अनन्तरं। पूर्वं किमासीत् इति वदामि। तत्र ये श्रौतयागाः भवन्ति येषां विवरणं तत्र श्रौतसूत्रेषु सम्यक्तया प्रतिपादितं वर्तते। तत्र ये जिज्ञासवः सन्ति तैः तत्र श्रौतसूत्राण्यपि द्रष्टव्यानि। तत्र भूयान् विचारः अस्माकं संस्कृतेः वर्तते, यागसंस्कृतेः। तत्र यः तत्र षडङ्गवेदाध्यायी स एव ऋत्विक् भवति, या षडङ्गवेदाध्यायी स एव यजमानः भवति। यजमानोऽपि तत्र श्रोत्रियः श्रौत्राग्निधारकः, याजकोऽपि श्रोत्रियः श्रौत्राग्निधारकश्च भवति इति तत्र प्रतिपादितं श्रौतग्रन्थेषु। स एव श्रौतकर्म कर्तुम् अर्हति, स एव तस्य कृते तत्र किं नाम तत्र अधिकारी भवति, तस्य कर्मणः अधिकारी भवति। अद्य तु प्रायः श्रूयते केचन राजसूय इति यज्ञं कुर्वन्ति, केचन अश्वमेध यज्ञं कुर्वन्ति। किं कुर्वन्ति वा त एव जानन्तु, तस्मिन् विषये काचन टिप्पणी अस्माभिः न करणीया। यतो हि यावत् तत्कर्म विषये योग्यता न भवति, अधिकारी न भवति। यतो हि अस्माकं तत्र संस्कृतौ यानि यानि कर्माणि सन्ति तत्र अधिकारी निर्णयः पूर्वमेव भवति। अधिकारी निर्णये सति एव तत्र प्रवृत्तिः क्रियते इति अस्माकं तत्र कश्चन नियमः संस्कृतौ वर्तते। अत एव अत्रापि कथितं वर्तते विद्वान् यजेत विद्वान् याजयेत्। अर्थात या षडङ्गवेदाध्यायी स एव याजकः भवतु, या षडङ्गवेदाध्यायी स एव यजमानः भवतु, एवं रूपेण तादृशी प्रवृत्तिः वर्तते। अतएव तत्र एकः तत्र नियमः वर्तते, यः देवो भूत्वा देवं यजेत् इति। देवो भूत्वा देवः कः भवति? यः तत्र 100% सात्विकः भवति। सात्विकः कथं भवेत्? आचारैः तत्र जितेन्द्रियत्वेन ईश्वराराधनत्वेन ये अस्माकं तत्र षड् दोषाः सन्ति, काम क्रोध लोभ मोह मत्सराद प्रभृतयः, तेषां तत्र अस्माकं जीवने यदा अभावः भवति तदेव सात्विकत्वम् अस्मासु आगच्छति सम्यक् रूपेण। तदैव वयं देवस्वरूपत्वं प्राप्नुमः। तदनन्तरं यदा देवाराधनं कुर्मः तदा सा आराधना अस्माकं सफला भवति। अन्यथा प्रायः जनाः कहते हैं, अहं तु बहु पूजनं करोमि, बहु जपं करोमि, बहु तपस्यां करोमि, किमपि फलं न लभते। तस्य कारणमेव एवं वर्तते। यतो हि यादृशी आवश्यकता अधिकारिणः कृते भवति, सा आवश्यकता भवता न पूरिता भवति, भी न पूरिता वर्तते, अस्मादेव तस्य फलं सम्यक्तया न लभते। एवं रूपेण तत्र समाधानं वर्तते, विचारश्च वर्तते। तर्हि अस्माकं प्रवृत्तिः तादृशविधाने ऋत्विक्कर्म विषये कथं स्यात् एतदर्थं व्याकरणस्य विषये कथनं वर्तते। व्याकरणस्य अध्ययनम् अस्माकं कृते आवश्यकं भवति। अर्थात् आर्तुजीनः स्याम् इत्यध्येयं व्याकरण इत्यस्य किं तात्पर्यम्? अर्थात् शास्त्रीयः यः यजमान नियमः वर्तते तस्मिन् विषये वयं सिद्धाः स्याम। एवं तत्र यजमानस्य ये नियमाः, याजकस्य च ये नियमाः सन्ति, ते नियमाः अस्मासु तदैव सम्यक्तया भवितुमर्हन्ति यदा व्याकरणस्य सम्यक् ज्ञानम् अस्मासु वर्तते, अन्यथा न भवितुमर्हति। कथं न भवितुमर्हति? अत्र
आचार्याः भाष्यकारः प्रतिपादयन्ति यः यो वा इमां पदसः श्वरसः अक्षरसः वाच्यं विदधाति अर्थात यह पदशः पदानां स्वरूपं कथं स्यात् अत्र संख्यैक वचनाच्च वीप्सायाम् इति सूत्रेण अत्र षन् प्रत्ययः भवति शस् प्रत्ययः तो शस् प्रत्यय सति स्वरसः पदशः स्वरसः अक्षरसः एवं रूपेण पदशः इत्यर्थात् पदस्यापि उच्चारणं सम्यक्तया अस्माभिः कृतं स्यात् एवं स्वराणामपि एतस्य पदस्य वाक्यस्य वाक्यं कः स्वरः भवेत् स्वर विषयेपि सम्यक् ज्ञानम् अस्मासु स्यात् अक्षरशः अर्थात् अक्षराणामपि सम्यक् ज्ञानं स्यात् तो पदशुद्धिः स्वरशुद्धिः अक्षरशुद्धिः अक्षर इत्यनेन कस्य ग्रहणम् पद इत्यनेन कस्य ग्रहणम् स्वर इत्यनेन कस्य ग्रहणम् तावत् विचारणीयं वर्तते तो अत्र पदविषये ग्रहणं भवति तत्र वैदिकं यत् पदं मंत्र घटकं वर्तते यत्र तत् पदमेव पदत्वेन अत्र स्वीकरणीयं यथा इखे त्वरजे त्वा इत्यत्र इखे त्वा ऊर्जे त्वा एवं रूपेण पृथक् पृथक् पद स्वरूपं वर्तते स्वरशः प्रत्येकं पदस्य भिन्नः भिन्नः स्वरः भवति कश्चन तत्र आद्युदात्तः शब्दः भवति कश्चन तत्र अन्तोदात्तः भवति सामान्यरूपेण यत् प्रातिपदिकं तदेकं सूत्रं वर्तते फिषोन्तोदात्तः इति सूत्रेण तत्र अन्तोदात्तः भवति किन्तु कश्चन एवं भूतः शब्दः वर्तते यः तत्र नित प्रत्ययान्तः अथवा इत प्रत्ययान्तः तर्हि नित्याद्रनित्यं इति सूत्रेण सः आद्युदात्तः भवति कश्चन मध्योदात्तोऽपि भवति एवं रूपेण तत्र स्वरविधानं जायते एवं रूपेण यानि तिङन्तानि पदानि सन्ति तेषां विषये अपि तत्र यथा एधते इति स्वरूपं वर्तते एधते अत्र ते इति तत्र प्रत्ययस्वरतात् उदात्तः भवति यथा एधते इति रूपं यत् वर्तते तत्र ते घटकः एकारः उदात्तः भवति अन्ये सर्वे स्वराः अनुदात्तः भवन्ति किन्तु पचति यदा उच्यते भवति यदा उच्यते तर्हि तत्र यः शप् वर्तते यः तिप् वर्तते एकं सूत्रं वर्तते तत्र अनुदात्तं सुप्पितौ तो सुप विभक्ति एवं पित प्रत्ययः यः भवति सः अनुदात्तः भवति फलतः भवति इत्यत्र पचति इत्यत्र धातुघटकः यः स्वरः स एव उदात्तः भवति यत्र भवति यत्र भा घटकः हकारः पच इत्यत्र प घटकः हकारः उदात्तः भवति एवं रूपेण तथा स्वरस्य ज्ञानं स्वरवैदिक प्रक्रियायां सम्यक्तया प्रतिपादितं वर्तते स्वरस्यापि ज्ञानं सम्यक्तया स्यात् अक्षरशः ज्ञानम् अक्षराणाम् उच्चारणं प्रायः तत्र भिन्नम् उच्चारणं जनाः कुर्वन्ति तस्य अनर्थमपि भवति अतएव तत्र व्याकरणविषये तत्र प्रतिपादितं वर्तते यद्यपि बहुनाधीशे तथापि पठपुत्र व्याकरणं स्वजनः श्वजनो मा भूत् सकलः शकलः सकृच्छकृत् एवं रूपेण तत्र प्रतिपादनं भवन्तः सर्वे जानन्ति एव तर्हि अत्र शकारस्य उच्चारणं कथं स्यात् षकारस्य उच्चारणं कथं स्यात् सकारस्य उच्चारणं कथं स्यात् क्षत्रि क्ष इति उच्चारणं स्यात् क्ष इति उच्चारणं वा स्यात् किम् उच्चारणं स्यात् प्रायः इति एवं ञ इति उच्चारणं स्यात् ज्ञ इति उच्चारणं स्यात् ज्ञ इति उच्चारणं स्यात् ञ इति उच्चारणं स्यात् प्रायः संयुक्ताक्षरविषये सर्वेपि प्रायः भ्रान्ताः भवन्ति ये विद्वांसः सन्ति ते एव अभ्रान्ताः भवन्ति इति कृत्वा तेषां सर्वेषां शब्दानाम् उच्चारणं सम्यक्तया करणीयम् अपि च एकः प्रश्नः अपरोऽपि भवति कः प्रश्नः अक्षर इति शब्देन कस्य ग्रहणं स्यात् तो अक्षर इति शब्देन कस्य ग्रहणं स्यात् इति विषये अपि तावद् विचारः करणीयः केन रूपेण अक्षराणां ज्ञानम् अस्माभिः स्यात् कथं वयं तत्र अक्षराणां ज्ञानम् अस्माभिः कृतं स्यात् वा इति तत्र विचारः करणीयः कैयटः कथयति अक्षरं व्यञ्जनसहितः अच् अर्थात् यादृशः वर्णः अस्माभिः व्यवहारे स्वीक्रियते
व्यवहारे किं वयं स्वीकुर्मः तत्र तत्र व्यञ्जनसहिता अच अस्माभिः स्वीक्रियते। यथा क ख ग इति वयं वदामः तो क इति कथनेन अकारसहितः ककार अस्माभिः स्वीक्रियते। व्यञ्जनस्य तत्र स्वरूपमपि तादृशं वर्तते। अचम विना विगता अंजना अभिव्यक्ति यस्य तत् व्यञ्जनम् इति व्यञ्जन शब्दस्य तत्र व्युत्पत्तिलभ्यः अर्थः वर्तते। तो तेन रूपेण तत्र यद् व्यञ्जनं वर्तते तस्य स्वरूपं यद् वर्तते तत् अच रहितम् एव ग्राह्यम्। अतएव तत्रापि विचारितं वर्तते। यथा लघु सिद्धांत कौमुद्यां सिद्ध कौमुद्यां अत्र सिद्धांत कौमुद्यां कथितं वर्तते अकारादिषु अकारः उच्चारणार्थ अर्थात तत्र हयवरट् लण् इत्यादिषु अकारादिषु यः अकारः वर्तते सः तत् विशिष्टः एव न गृह्यते अपितु तत्र अकार रहितः एव गृह्यते। अकारस्य केवलं उच्चारण सौकर्याय प्रयुक्तः वर्तते। तो तर्हि कस्य ग्रहणं करणीयम्? अकार सहितस्य व्यञ्जनस्य वा ग्रहणं करणीयम् अक्षरशः इति इत्यत्र अक्षरपदेन अथवा तत्र स्वर रहितस्य अर्थात् अज रहितस्य व्यञ्जनस्य ग्रहणं करणीयम्। किन्तु अत्र वदति कैयटः व्यञ्जन सहितः अच इति एव ग्रहणं करणीयम्। एवमेव तत्र प्रथम व्याख्याकारः यह भर्तृहरिः सोऽपि प्रदीपटीकायाम् अक्षर सहितः अच व्यञ्जन सहितः अच एवं रूपेण सोऽपि तत्र अक्षर शब्देन तस्य ग्रहणं करोति। किन्तु नागेशभट्टः किमपि भिन्नं वदति। सः कथयति वर्णं बाहुः इति पूर्वसूत्रे इति भाष्यात् वर्ण मात्रम् इत्यन्ये सः कथयति। अर्थात् केवलं व्यञ्जन मात्रमेव अक्षरपदेन ग्रहणीयम् अथवा स्वर मात्रं व्यञ्जनपदेन अक्षरपदेन ग्रहणीयम्। अर्थात् स्वरमात्रं तत्र व्यञ्जनमात्रम्। एवं रूपेण तत्र द्विधा स्थितिः आगच्छति। तर्हि अत्र समाधानं किं स्यात्? यतोहि तत्र संशयः भवति। अत्र अक्षरपदेन व्यञ्जन सहितः अच गृह्यते अथवा स्वतंत्र रूपेण स्वरः गृह्यते व्यञ्जनं स्वतंत्र रूपेण गृह्यते अर्थात् अज रहितं व्यञ्जनं गृह्यते। एवं रूपेण किमपि तत्र विचारणीयं स्यात् किमत्र ग्रहणीयम्? अत्र सामान्य रूपेण व्यञ्जन सहिते अचि एव तत्र व्यवहारः दृश्यते प्रयोगस्य। यतोहि प्रायः वयं वदामः तत्र अनुष्ठानविशेषे पञ्चाक्षरः शिवमन्त्रः, अष्टाक्षरो नारायणमन्त्रः, द्वादशाक्षरो वासुदेवस्य। एवं रूपेण तत्र एतेषां मन्त्राणां यानि अक्षराणि कथितानि सन्ति तानि सर्वाणि व्यञ्जन तत्र असहितानि व्यञ्जनानि एव गृहीतानि सन्ति अक्षरपदेन। अयं विषयः तत्र धर्मशास्त्रे तथा दृष्टः। वेदेपि तथा ये यजामहे इति पञ्चाक्षरम् एवं रूपेण वेदेपि कथितं वर्तते। तो अत्रापि तत्र पञ्चाक्षरं ये यजामहे इति पञ्चाक्षरं यद् वेदे कथनं वर्तते तेन रूपेणापि ज्ञायते यद् व्यञ्जन सहित अदेव गृह्यते। अपि च एकं वार्तिकं वर्तते तत्र चतुरश्छता वा वाक्षाद्यरलोपश्च नहीं चतुरच्छता वाद्यक्षरलोपश्च। तो अत्रापि अक्षर इत्यनेन केवलं तत्र तस्यैव स्वर सहित व्यञ्जनस्यैव ग्रहणं कृतं वर्तते। अपि च अग्रे दशम्यां पुत्रस्य इत्यस्य व्याख्यानं भविष्यति। यस्य विषयस्माकं यस्य व्याख्यानं सम्यक्तया वैशद्येन भविष्यति। तत्रापि भाष्ये
उक्तं वर्तते द्व्यक्षरं चतुरक्षरं वा कृतं कुर्यान्न तथितम्। अतः द्व्यक्षरपदेन चतुरक्षरपदेनापि व्यञ्जनसहितः अचः ग्रहणं वर्तते अक्षरपदेन। तर्हि व्यवहारे सर्वत्र तत्र स्वरसहितः व्यञ्जनवर्णः एव गृह्यते, न केवलं तत्र व्यञ्जनमात्रं गृह्यते इति प्रायः अस्माभिः दृश्यते। तर्हि अत्र व्याकरणे किं करणीयम्? तो व्याकरणे तत्र केवलं वर्णमात्रम् अर्थात् व्यञ्जनमात्रं स्वरमात्रं वा गृह्यते। तो अनेन विवेचनद्वयेन ज्ञायते यद् वर्णपदेन अक्षरपदेन कुत्रापि केवलं व्यञ्जनमात्रस्य केवलं स्वरमात्रस्य ग्रहणं भवति, क्वचिच्च व्यञ्जनसहितस्य अचः अक्षरपदेन ग्रहणं भवति। अनेन यथा प्रसंगम यथा शास्त्रम यत्र यत्र च येन येन अक्षर शब्देन यस्य यस्य ग्रहणं क्रियते साधुत्व परिज्ञानाय शास्त्र संरक्षणाय तेन शब्देन तस्य सत्तेन सर्वत्र तस्य ग्रहणं, यतो हि अत्र वेद विषयकः विचारः अत्र वर्तते। फलतः अत्र व्यञ्जन सहित अचः ग्रहणं करणीयम् एतस्मिन् पक्षे, अन्यत्र यथा विचारः तथा ग्रहणं करणीयम् इत्येव सम्यक् विचारः अस्माभिः तत्र यथा शास्त्रं विहितः मन्ये समेषां तत्र एतस्मिन् विषये बोधः भवेत् इत्येव उक्त्वा सर्वान् प्रणमामि तत्र विरमामि। जयतु संस्कृतं, जयतु भारतम्।